हरि ओम् नमो नमः अथ सुभाषितम् युद्धं च प्रातरुत्थानं भोजनं सह बन्धुभिः युद्धं च प्रातरुत्थानं भोजनं सह बन्धुभिः स्त्रियम् आपद्गतां रक्षे चतुः शिक्षेतकुक्कुटा स्त्रियम् आपद्गतां रक्षे चतुः शिक्षेतकुक्कुटा अस्मिन् सुभाषिते इदं निगदितमस्ति कुक्कुटात् युद्धं प्रातः उत्थानं बन्धुभिस्सह भोजनम् अपाहृतां स्त्रियं रक्षेच्च इति चतुः चतुर्गुणान् शिक्ष्येतः अत्र कुक्कुटात् किं किं शिक्षणीयं तत् वर्णितमस्ति कुक्कुटः एकः क्षेत्रगृहपालितः पक्षिविशेषः परन्तु स एव प्रातः यथाकालम् उत्तिष्ठति आवश्यकस्थले युद्धं करोति बन्धुभिः सह एकत्र मिलित्वा भोजनं करोति आपद्गतां स्त्रियं रक्षति क्षेत्रे अपि तस्मात् एते चत्वारः गुणाः शिक्षणीयः आधुनिकः मनुष्यः स्वार्थपरः सर्पः स्वार्थं समीयते विपदि भार्यां रक्षितुं स पश्चात्पद भवति एव यथा कालं शयनं न त्यजति बन्धुभिः सह भोजनं तेन नात्रियते अतः सामाजिकः भवितुं एतादृशस्य जनस्य कृते कुक्कुटगुणः अतीव आवश्यकः धन्यवादः हरि ओम्।